హరే కృష్ణ. శ్రీమన్నారాయణీయం దశకం 87. కుచేల నామ భవతః సతీర్థ్యతాం గతః స సాందీపని మందిరే ద్విజః త్వదేకరాగేణ ధనాది నిస్పృహో దినాని నిన్యే ప్రశమీ గృహాశ్రమీ సమానశీలాపి తదీయవల్లభా తథైవ नो चित्तजयं समेयुषे कदाचिदूचे बत वृत्तिलब्धये रमापतिः किन्न सखा निषेव्यते इति ऋतोऽयं प्रिययाक्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययो वहन् पटान्ते पृथुकानपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवाति सम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथय पुरा कृतम् यदिन्दनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रपाशुषोऽस्मात् पृथुकं बलादर्थं प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं नन्वियतेति सम्भ्रमाद् रमा किलोपेत्यकरं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्ने कनिशं महासुखं बता परेद्युद्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाचिष्य मदास्यदच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधिः पुनः क्रमादपश्यन्मणिदि प्रमालयं किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखीपुरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान्. श्रीकृष्णाय परब्रह्मणे नमः. नारायण अखिलगुरो भगवन्नमस्ते.